ओम श्री गणेशाय नमः। श्री सूर्यमंडल स्तोत्र। नमः सवित्रे जगदेक चक्षुषे जगत प्रसूति स्थितिनाश हेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं
यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं।
सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां
तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं
पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं
प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं
तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां
योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं
यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदो स्मरन्ति पुनातु मां
तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं
वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नमः सवित्रे जगदेकचक्षुषे जगतः प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्या युगधारिणे नमः यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजो मयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं गूढमते प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुः सामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योग पथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः
यनमण्डलं वेदविदो स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते।